पेज् नम्बर् 221. वृक्षः पूर्वम् अङ्गुरः आसीत्. भवती महिला पूर्वं बालिका आसीत्. भवनं पूर्वं कुटीरम् आसीत्. त्वं धनिकः पूर्वं दरिद्रः आसीः. सा कोमला पूर्वं कठोरा आसीत्. त्वं कुपितः पूर्वं शान्तः आसीः. एतौ कुरूपौ पूर्वं सुन्दरौ आस्ताम्. त्वं मित्रं पूर्वम् अपरिचितः आसीः. अहम् अध्यापकः पूर्वं छात्रः आसम्. वयं सज्जनाः पूर्वं दुष्टाः आस्म. युवां धनिकौ पूर्वं दरिद्रौ आस्तम्. यूयं सेवापराः पूर्वं स्वार्थपराः आस्त. आवां चतुरौ पूर्वं मन्दौ आस्व. जन्तुशालायां मयूरः आसीत्. सः अनृत्यत्. जन्तुशालायां सिंहः आसीत्. सः अगर्जत्. जन्तुशालायां वानरः आसीत्. सः अरोहत्. जन्तुशालायां हरिणः आसीत्. सः अधावत्. जन्तुशालायाम् अश्वः आसीत्. सः अखाथत्. ॐ तत्सत्.